Spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Oh, oh, oh. ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरम्। यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्। Pranams to the Lord. Pranams to all the Mahatmas in tonight's Valmiki Ramayana session. We are in the 11th Sarga, and we have seen first 5 mantras. Let's quickly revise it. Ekadashah Sargah. भूय एव हि राजेन्द्र शृणु मे वचनं हितं यथा सदेव प्रवरः कथयामास बुद्धिमान् इक्ष्वाकूणाङ्कुले जातः भविष्यति सुधार्मिकः नाम्ना दशरथो राजा श्रीमान् सत्यप्रतिश्रवः अङ्गराजेन सख्यं च तस्य राज्ञो भविष्यति कन्या चास्य महाभागा शान्ता नाम भविष्यति पुत्रस्त्वङ्गस्य राज्ञस्तु रोमपाद इति श्रुतः तं स राजा दशरथः गमिष्यति महायशाः अनपत्योऽस्मि धर्मात्मन् शान्ता भर्ता मम क्रतुम् आहरे तत्त्वया ज्ञप्तः संतानार्थं कुलस्य च। Till here we have seen. Now let us continue from this. Volunteers, please raise hands. Lalita ji, let's start first with you. Number 6. श्रुत्वा राज्ञोऽथ तद्वाक्यम् श्रुत्वा राज्ञोऽथ तद्वाक्यम् मनसा स विचिन्त्य च प्रदास्यते पुत्रवन्तम् शान्ता भर्तारमात्मवान्
कृत्वा राज्ञोऽथ तद्वाक्यं मनसा स विचिन्त्य च श्रुत्वा राज्ञोऽथ तद्वाक्यं मनसा स विचिन्त्य च प्रदास्यते पुत्रवन्तं शान्ता भर्तारमात्मवान् प्रदास्यते पुत्रवन्तं शान्ता भर्तारमात्मवान् श्रुत्वा राज्ञोऽथ तद्वाक्यं मनसा स विचिन्त्य च प्रदास्यते पुत्रवन्तं शान्ता भर्तारमात्मवान् श्रुत्वा राज्ञोऽथ तद्वाक्यं मनसा स विचिन्त्य च प्रदास्यते पुत्रवन्तं शान्ता भर्तारमात्मवान् प्रतिगृह्यं च तं विप्रं प्रतिगृह्य च तं विप्रं स राजा विगतज्वरः स राजा विगतज्वरः आहरिष्यति तं यज्ञम् आहरिष्यति तं यज्ञम् प्रहृष्टेनान्तरात्मना प्रहृष्टेनान्तरात्मना प्रगृह्यं च तं विप्रं स राजा विगतज्वरः प्रतिगृह्य च तं विप्रं स I राजा missing the anuswara pratigruhyam च प्रतिगृह्यं च तं विप्रं स राजा विगतज्वरः तज्ज्वरा द्वित्वा तज्ज्वरः प्रतिगृह्य च सारी प्रतिगृह्यं च तं विप्रं गृह्य च प्रतिगृह्यं च ञ ओके सारी प्रतिगृह्यं च तं विप्रं स राजा विगतज्वरः आहरिष्यति तं यज्ञं प्रहृष्टेनान्तरात्मना आहरिष्यति तं यज्ञं प्रहृष्टेनान्तरात्मना प्रतिगृह्यं च तं विप्रं स राजा विगतज्वरः आहरिष्यति तं यज्ञं प्रहृष्टेनान्तरात्मना प्रतिगृह्यं च तं विप्रं स राजा विगतज्वरः आहरिष्यति तं यज्ञं प्रहृष्टेनान्तरात्मना तं च राजा दशरथः तं च राजा दशरथः यशस्कामः कृताञ्जलिः यशस्कामः कृताञ्जलिः रेष्यशृङ्गं द्विजश्रेष्ठम् ऋष्यशृङ्गं द्विजश्रेष्ठम् वरयिष्यति धर्मवित् वरयिष्यति धर्मवित् यज्ञार्थं प्रसवार्थं च यज्ञार्थं प्रसवार्थं च स्वर्गार्थं च नरेश्वरः स्वर्गार्थं च नरेश्वरः लभते च सतं कामम् लभते च सतं कामम् द्विजमुख्याद्विषां पतिः द्विजमुख्यात् विशां पतिः च राजा दशरथः यशस्कामः कृताञ्जलिः ऋष्यशृङ्ग ओ सारी तं च राजा दशरथः यशस्कामः कृताञ्जलिः ऋष्यशृङ्गं द्विजश्रेष्ठं वरयिष्यति धर्मवित् ऋष्यशृङ्गं द्विजश्रेष्ठं वरयिष्यति धर्मवित् यज्ञार्थं प्रसवार्थं च स्वर्गार्थं च नरेश्वरः यज्ञार्थं च प्रसवार्थं च स्वर्गार्थं च नरेश्वरः लभते च सतं कामं द्विजमुख्याद्विषां पतिः लभते च सतं कामं द्विजमुख्यात् विशां पतिः तं च राजा दशरथः
यशस्कामः कृताञ्जलिः ऋष्यशृङ्गं द्विजश्रेष्ठम् वरयिष्यति धर्मवित् यज्ञार्थं प्रसवार्थं च स्वर्गार्थं च नरेश्वरः लभते च सतं कामं द्विजमुख्यात् विशाम्पतिः च राजा दशरथः यशस्कामः कृताञ्जलिः ऋष्यशृङ्गं द्विजश्रेष्ठम् वरयिष्यति धर्मवित् यज्ञार्थं प्रसवार्थं च स्वर्गार्थं च नरेश्वरः लभते च सतं कामम् द्विजमुख्यात् विशाम्पतिः पुत्राश्चास्य भविष्यन्ति पुत्राश्चास्य भविष्यन्ति चत्वारो मितविक्रमाः चत्वारो मितविक्रमाः वंशप्रतिष्ठानकराः वंशप्रतिष्ठानकराः सर्वभूतेषु विश्रुताः सर्वभूतेषु विश्रुताः पुत्राश्चास्य भविष्यन्ति चत्वारो मितविक्रमाः पुत्राश्चास्य भविष्यन्ति चत्वारो मितविक्रमाः वंशप्रतिष्ठानकराः सर्वभूतेषु विश्रुताः वंशप्रतिष्ठानकराः सर्वभूतेषु पुत्राश्चास्य भविष्यन्ति चत्वारो मितविक्रमाः वंशप्रतिष्ठानकराः सर्वभूतेषु वित्ताः पुत्राश्चास्य भविष्यन्ति चत्वारो मितविक्रमाः वंशप्रतिष्ठानकराः सर्वभूतेषु विश्रुताः। राधा कृष्णन जी। एवं सदैव प्रवरः एवं सदैव प्रहरः देवप्रवरः एवं सदैव प्रवरः पूर्वं कथितवान् कथाम् पूर्वं कथितवान् कथाम् सनत्कुमारो भगवान् सनत्कुमारो भगवान् पुरा देवयुगे प्रभुः पुरा देवयुगे प्रभुः एवं सदैव प्रवरः पूर्वं कथितवान् कथा सनत्कुमारो sorry कथा I should stop sorry एवं सदैव प्रवरः पूर्वं कथितवान् कथाम् सनत्कुमारो भगवान् पुरा देवयुगे प्रभुः सनत्कुमारो भगवान् पुरा देवयुगे प्रभुः एवं सदैव प्रवरः पूर्वं कथितवान् कथाम् सनत्कुमारो भगवान् पुरा देवयुगे प्रभुः एवं सदैव प्रवरः पूर्वं कथितवान् कथा सनत्कुमारो भगवान् पुरा देवयुगे प्रभुः सत्वं पुरुषशार्दूल सत्वं पुरुषशार्दूल समानयसु सत्कृतम् समानयसु सत्कृतम् स्वयमेव महाराज स्वयमेव महाराज गत्वा सबलवाहनः गत्वा सबलवाहनः सत्वं पुरुषशार्दूल समानयसु सत्कृतम् सत्वं पुरुषशार्दूलः समानयसु सत्कृतम्
सुसत्कृतम् स्वयमेव महाराज गत्वा सबलवाहनः स्वयमेव महाराज गत्वा सबलवाहनः सत्वं पुरुषशार्दूल समानय सुसत्कृतम् स्वयमेव महाराज गत्वा सबलवाहनः तत्त्वं पुरुषशार्दूल समानय सुसत्कृतं स्वयमेव महाराज गत्वा सबलवाहनः सुमन्त्रस्य वचः श्रुत्वा सुमन्त्रस्य वचः श्रुत्वा हृष्टो दशरथोऽभवत् पृष्टो दशरथोऽभवत् अनुमान्य वसिष्ठं च अनुमान्य वसिष्ठं च सूतवाक्यं निशाम्य च भूतवाक्यं निशाम्य च वाक्यं सुमन्त्रस्य वचः श्रुत्वा हृष्टो दशरथोऽभवत् सुमन्त्रस्य वचः श्रुत्वा पृष्टो दशरथोऽभवत् अनुमान्य वसिष्ठं च सूतवाक्यं निशाम्य च अनुमान्य वसिष्ठं च सूतवाक्यं निशाम्य च सुमन्त्रस्य वचः श्रुत्वा पृष्टो दशरथोऽभवत् अनुमान्य वसिष्ठं च सूतवाक्यं निशाम्य च सुमन्त्रस्य वचः श्रुत्वा हृष्टो दशरथोऽभवत् अनुमान्य वसिष्ठं च सूतवाक्यं निशाम्य च सान्तः पुरः सहामात्यः सान्दः पुरः सहामात्यः प्रययौ यत्र सद्विजः प्रययौ यत्र सद्विजः वनानि सरितश्चैव वनानि सरितश्चैव व्यतिक्रम्य शनैः शनैः व्यतिक्रम्य शनैः शनैः तान्तः पुरः सहामात्यः प्रययौ यत्र सद्विजः सान्दः पुरः सहामात्यः प्रययौ यत्र सद्विजः वनानि सरितश्चैव व्यतिक्रम्य शनैः शनैः वनानि सरितश्चैव व्यतिक्रम्य शनैः शनैः सान्दः पुरः सहामात्य प्रययौ यत्र सद्विजः वनानि सरितश्चैव व्यतिक्रम्य शनैः शनैः सान्तः पुरः सहामात्यः प्रययौ यत्र सद्विजः वनानि सरितश्चैव व्यतिक्रम्य शनैः शनैः अभिचक्राम तन्देशम् यत्र वै मुनिपुङ्गवः यत्र वै मुनिपुङ्गवः आसाद्य तन्द्विजः श्रेष्ठम् आसाद्य तन्द्विजः श्रेष्ठम् रोमपादसमीपगम् रोमपादसमीपगम् अभिचक्राम तन्देशम् यत्र वै मुनिपुङ्गवः अभिचक्राम तन्देशम् यत्र वै मुनिपुङ्गवः आसाद्य तन्द्विजः श्रेष्ठम् रोमपादसमीपगम् आसाद्य तन्द्विजः श्रेष्ठम् रोमपादसमीपगम् अभिचक्राम तन्देशम् यत्र वै मुनिपुङ्गवः आसाद्य तन्द्विजः श्रेष्ठम् रोमपादसमीपगम्
अभिचक्रामतन्देशं यत्र वै मुनिपुङ्गवः आसाद्य तन्द्विजश्रेष्ठं रोमपादसमीपगम् निखिलाची ऋषिपुत्रं ददर्शार्थः ऋषिपुत्रं ददर्शार्थः दीप्यमानमिवानलम् दीप्यमानमिवानलम् ततो राजा यथा योग्यम् ततो राजा यथा योग्यम् पूजाञ्चक्रे विशेषतः पूजाञ्चक्रे विशेषतः ऋषिपुत्रं ददर्शार्थः दीप्यमानमिवानलम् ऋषिपुत्रं ददर्शार्थः दीप्यमानमिवानलम् ततो राजा यथा योग्यम् पूजाञ्चक्रे विशेषतः ततो राजा यथा योग्यम् पूजाञ्चक्रे विशेषतः ऋषिपुत्रं ददर्शार्थः दीप्यमानमिवानलम् ततो राजा यथा योग्यम् पूजाञ्चक्रे विशेषतः ऋषिपुत्रं ददर्शार्थः दीप्यमानमिवानलम् ततो राजा यथा योग्यम् पूजाञ्चक्रे विशेषतः सखित्वा तस्य वैराज्ञः सखित्वान्तस्य वैराग्यः सखित्वात् That's what I was saying. सखित्वात्तस्य वैराग्यः प्रहृष्टेनान्तरात्मना प्रहृष्टेनान्तरात्मना रोमपादेन चाख्यातम् रोमपादेन चाख्यातम् ऋषिपुत्राय धीमते ऋषिपुत्राय धीमते सखित्वा तस्य वैराज्ञः प्रहृष्टेनान्तरात्मना सखित्वात्तस्य वैराग्यः प्रहृष्टेनान्तरात्मना रोमपादेन चाख्यातम् रोमपादेन चाख्यातम् ऋषिपुत्राय धीमते रोमपादेन चाख्यातम् ऋषिपुत्राय धीमते सखित्वात्तस्य वैराग्यः प्रहृष्टेनान्तरात्मना रोमपादेन चाख्यातम् ऋषिपुत्राय धीमते सखित्वा तस्य वैराज्ञः प्रहृष्टेनान्तरात्मना रोमपादेन चाख्यातम् ऋषिपुत्राय धीमते सख्यं सम्बन्धकं चैव सख्यं सम्बन्धकं चैव तदा तं प्रत्यपूजयत् तदा तं प्रत्यपूजयत् एवं सुसत्कृतस्तेन एवं सुसत्कृतस्तेन सहोषित्वा नरर्षभः सहोषित्वा नरर्षभः सख्यं सम्बन्धकं चैव तदा तं प्रत्यपूजयत् सख्यं सम्बन्धकं चैव तदा तं प्रत्यपूजयत् एवं सुसत्कृतस्तेन सहोषित्वा नरर्षभः एवं सुसत्कृतस्तेन सहोषित्वा नरर्षभः सख्यं सम्बन्धकं चैव तदा तं प्रत्यपूजयत् एवं सुसत्कृतस्तेन सहोषित्वा नरर्षभः एवं not एवं सख्यं सम्बन्धकं चैव तदा तं प्रत्यपूजयत् एवं सुसत्कृतस्तेन सहोषित्वा नरर्षभः सप्ताष्टदिवसान् राजा
सप्ताष्टदिवसान् राजा राजानमिदमब्रवीत् राजानमिदमब्रवीत् शान्ता तव सुता राजन् शान्ता तव सुता राजन् सह भर्त्रा विशाम्पते सह भर्त्रा विशाम्पते सप्ताष्टदिवसान् राजा राजानमिदमब्रवीत् सप्ताष्टदिवसान् राजा राजानमिदमब्रवीत् शान्ता तव सुता राजन् सह भर्त्रा विशाम्पते शान्ता तव सुता राजन् सह भर्त्रा विशाम्पते सप्ताष्टदिवसान् राजा राजानमिदमब्रवीत् शान्ता तव सुता राजन् सह भर्त्रा विशाम्पते सप्ताष्टदिवसान् राजा राजानमिदमब्रवीत् शान्ता तव सुता राजन् सह भर्त्रा विशाम्पते मदीयन्नगरं यातु मदीयन्नगरं यातु कार्यं हि महदद्युतम् कार्यं कार्यं हि महदुद्यतम् महदुद्यतम् तथेति राजा संश्रित्य तथेति राजा संश्रुत्य गमनन्तस्य धीमतः गमनन्तस्य धीमतः मदीयन्नगरं यातु कार्यं हि महदुद्यतम् मदीयन्नगरं यातु कार्यं हि महदुद्यतम् तथेति राजा संश्रित्य गमनं तस्य धीमतः तथेति राजा संश्रुत्य गमनन्तस्य धीमतः मदीयन्नगरं यातु कार्यं हि महदुद्यमम् तथेति राजा संश्रुत्य गमनन्तस्य धीमतः मदीयन्नगरं यातु कार्यं हि महदुद्यतम् तथेति राजा संश्रित्य गमनं तस्य धीमतः सचेतजी उवाच वचनं विप्रम् उवाच वचनं विप्रं गच्छ त्वं सह भार्यया गच्छ त्वं सह भार्यया ऋषिपुत्रः प्रतिश्रुत्य ऋषिपुत्रः प्रतिश्रुत्य तथेत्याह नृपं तदा तथेत्याह नृपं तदा उवाच वचनं विप्रं गच्छ त्वं सह भार्यया उवाच वचनं विप्रं गच्छ त्वं सह भार्यया ऋषिपुत्रः प्रतिश्रुत्य तथेत्याह नृपं तदा ऋषिपुत्रः प्रतिश्रुत्य तथेत्याह नृपं तदा again that line ऋषिपुत्रः प्रतिश्रुत्य तथेत्याह नृपं तदा उवाच वचनं विप्रं गच्छ त्वं सह भार्यया ऋषिपुत्रः प्रतिश्रुत्य तथेत्याह नृपं तदा उवाच वचनं विप्रं गच्छ त्वं सह भार्यया ऋषिपुत्रः प्रतिश्रुत्य तथेत्याह नृपं तदा सनृपेणाभ्यनुज्ञातः सनृपेणाभ्यनुज्ञातः प्रययौ सह भार्यया तावन्योन्याञ्जलिं कृत्वा स्नेहात् संश्लिष्य चोरसा श्लिष्य शोचोरसा ननन्दतुर्दशरथः ननन्दतुर्दशरथः
रोमपादश्च वीर्यवान् रोमपादश्च वीर्यवान् ततः सुहृदमापृच्छ्य ततः सुहृदमापृच्छ्य प्रस्थितो रघुनन्दनः प्रस्थितो रघुनन्दनः ननन्दतुर्दशरथः रोमपादश्च वीर्यवान् ननन्दतुर्दशरथः रोमपादश्च वीर्यवान् ततः सुहृदमापृच्छ्य प्रस्थितो रघुनन्दनः ततः सुहृदमापृच्छ्य प्रस्थितो रघुनन्दनः स नृपेणाभ्यनुज्ञातः प्रययौ सह भार्यया तावन्योन्याञ्जलिं कृत्वा स्नेहात् संश्लिष्य तावन्योन्याञ्जलिं कृत्वा स्नेहात् संश्लिष्य चोरसा ननन्दतुर्दशरथः रोमपादश्च वीर्यवान् ततः सुहृदमापृच्छ्य प्रस्थितो रघुनन्दनः स नृपेणाभ्यनुज्ञातः प्रययौ सह भार्यया तावन्योन्याञ्जलिं कृत्वा स्नेहात् संश्लिष्य चोरसा ननन्दतुर्दशरथः रोमपादश्च वीर्यवान् ततः सुहृदमापृच्छ्य प्रस्थितो रघुनन्दनः पौरेषु प्रेषयामास पौरेषु प्रेषयामास कृत्वा शुप्रे पौरेषु प्रेषयामास दूतान् वै शीघ्रगामिनः दूतान् वै शीघ्रगामिनः क्रियतान्नगरं सर्वम् क्रियतान्नगरं सर्वम् क्षिप्रमेव स्वलङ्कृतम् क्षिप्रमेव स्वलङ्कृतम् पौरेषु प्रेषयामास दूतान् वै शीघ्रगामिनः पौरेषु प्रेषयामास दूतान् वै शीघ्रगामिनः क्रियतान्नगरं सर्वम् क्षिप्रमेव स्वलङ्कृतम् क्रियतान्नगरं सर्वं क्षिप्रमेव स्वलङ्कृतम् पौरेषु प्रेषयामास दूतान् वै शीघ्रगामिनः क्रियतान्नगरं सर्वं क्षिप्रमेव स्वलङ्कृतम् पौरेषु प्रेषयामास दूतान् वै शीघ्रगामिनः क्रियतान्नगरं सर्वं क्षिप्रमेव स्वलङ्कृतम् धूपितं सिक्तसम्पृष्टम् सम्पृष्टं धूपितं सिक्तसम्पृष्टम् धूपितं धूपितं सिक्तसम्पृष्टम् सम्प्रुवल सम्भ्रु धूपितं सिक्तसमृष्टम् पताकाभिरलङ्कृतम् पताकाभिरलङ्कृतम् ततः प्रहृष्टाः पौरास्ते ततः प्रहृष्टा पौरास्ते श्रुत्वा राजानमागतम् श्रुत्वा राजानमागतम् धूपितं सिक्तसम्पृष्टम् पताकाभिरलङ्कृतम् धूपितं सिक्तसमृष्टं पताकाभिरलङ्कृतम् ततः प्रहृष्टाः पौरास्ते श्रुत्वा राजानमागतम् ततः प्रहृष्टा पौरास्ते श्रुत्वा राजानमागतम् धूपितं सिक्तसमृष्टं पताकाभिरलङ्कृतम् ततः प्रहृष्टा पौरास्ते श्रुत्वा राजानमागतम् पताकाभिरह्रस्वाभि धूपितं सिक्तसम्भृष्टम् पताकाभिरलङ्कृतम् ततः प्रहृष्टाः पौरास्ते श्रुत्वा राजानमागतम् पद्माजी
तथा चक्रुश्च तत्सर्वम् तथा चक्रुश्च तत्सर्वम् राज्ञा यत् प्रेषितं तदा राज्ञा यत् प्रेषितं तदा ततस्वलङ्कृतौ राजा ततस्वलङ्कृतो राजा नगरं प्रविवेशः नगरं प्रविवेशः तथा चक्रुश्च तत्सर्वं राज्ञा यत् प्रेषितं तदा तथा चक्रुश्च तत्सर्वं राज्ञा यत् प्रेषितं तदा ततस्वलङ्कृतौ राजा नगरं प्रविवेशः ततस्वलङ्कृतो राजा नगरं प्रविवेशः तथा चक्रुश्च तत्सर्वं राज्ञा यत् प्रेषितं तदा ततस्वलङ्कृतो राजा नगरं प्रविवेशः. Your voice is so sweet, so melodious to hear your chant. तथा चक्रुश्च तत्सर्वं राज्ञा यत् प्रेषितं तदा ततस्वलङ्कृतौ राजा नगरं प्रविवेशः शङ्खदुन्दुभिर्निर्हरादैः निर्ह्रादैः शङ्खदुन्दुभिर्निर्ह्रादैः पुरस्कृत्वा द्विजर्षभम् पुरस्कृत्वा द्विजर्षभम् ततः प्रमुदिताः सर्वे ततः प्रमुदिताः सर्वे दृष्ट्वा वैनागराद्विजम् दृष्ट्वा वैनागराद्विजम् शङ्खदुन्दुभिर्निर्ह्रादैः पुरस्कृत्वा द्विजर्षभम् शङ्खदुन्दुभिर्निर्ह्रादैः पुरस्कृत्वा द्विजर्षभम् ततः प्रमुदिताः सर्वे दृष्ट्वा वैनागराद्विजम् ततः प्रमुदिताः सर्वे दृष्ट्वा वैनागराद्विजम् शङ्खदुन्दुभिर्निर्ह्रादैः पुरस्कृत्वा द्विजर्षभम् ततः प्रमुदिताः सर्वे दृष्ट्वा वैनागराद्विजम् शङ्खदुन्दुभिर्निर्ह्रादैः पुरस्कृत्वा द्विजर्षभम् ततः प्रमुदिताः सर्वे दृष्ट्वा वैनागराद्विजम् प्रवेश्यमानं सत्कृत्य नरेन्द्रेणेन्द्रकर्मणा नरेन्द्रेणेन्द्रकर्मणा यथा दिवि सुरेन्द्रेण सहस्राक्षेण काश्यपम् प्रवेश्यमानं सत्कृत्य नरेन्द्रेणेन्द्रकर्मणा प्रवेश्यमानौ सत्कृत्य नरेन्द्रेणेन्द्रकर्मणा यथा दिवि सुरेन्द्रेण सहस्राक्षेण काश्यपम् यथा दिवि सुरेन्द्रेण सहस्राक्षेण काश्यपम् प्रवेश्यमाणौ सत्कृत्य प्रवेश्यमानौ सत्कृत्य नरेन्द्रेणेन्द्रकर्मणा यथा दिवि सुरेन्द्रेण सहस्राक्षेण काश्यपम् प्रवेशमानं सत्कृत्य नरेन्द्रेणेन्द्रकर्मणा यथा दिवि सुरेन्द्रेण सहस्राक्षेण काश्यपम् अन्तःपुरं प्रवेश्यैनम्
पूजां कृत्वा च शास्त्रतः पूजां कृत्वा च शास्त्रतः कृतकृत्यं तदात्मानम् कृतकृत्यं तदात्मानम् मेने तस्योपवाहनात् मेने तस्योपवाहनात् अन्तःपुरं प्रवेश्यैनं पूजां कृत्वा च शास्त्रतः अन्तःपुरं प्रवेश्यैनं पूजां कृत्वा च शास्त्रतः कृतकृत्यं तदात्मानं मेने तस्योपवाहनात् कृतकृत्यं तदात्मानं मेने तस्योपवाहनात् अन्तःपुरं प्रवेश्यैनं पूजां कृत्वा च शास्त्रतः कृतकृत्यं तदात्मानं मेने तस्योपवाहनात् अन्तःपुरं प्रवेश्यैनं पूजां कृत्वा च शास्त्रतः कृतकृत्यं तदात्मानं मेने तस्योपवाहनात् अन्तःपुराणि सर्वाणि अन्तःपुराणि सर्वाणि शान्तान् दृष्ट्वा तथागताम् शान्तान् दृष्ट्वा तथागताम् सह भर्त्रा विशालाक्षीम् सह भर्त्रा विशालाक्षीम् प्रीत्यानन्दनुम प्रीत्यानन्दमुपागमन् प्रीत्यानन्दमुपागमन् अन्तःपुराणि सर्वाणि शान्तान् दृष्ट्वा तथागता अन्तःपुराणि सर्वाणि शान्तान् दृष्ट्वा तथागताम् सह भर्त्रा विशालाक्षी प्रीत्यानन्दमुपागमन् सह भर्त्रा विशालाक्षीं प्रीत्यानन्दमुपागमन् अन्तःपुराणि सर्वाणि शान्तान् दृष्ट्वा तथागताम् सह भर्त्रा विशालाक्षीं प्रीत्यानन्दमुपागमन् अन्तःपुराणि सर्वाणि शान्तान् दृष्ट्वा तथागता सह भर्त्रा विशालाक्षी प्रीत्यानन्दमुपागमन् It's one only verse, you continue. पूज्यमाना तु ताभिः सा पूज्यमाना तु ताभिः सा राज्ञा चैव विशेषतः राज्ञा चैव विशेषतः उवास तत्र सुखिता उवास तत्र सुखिता कञ्चित् कालं सह द्विजा कञ्चित् कालं सह द्विजा पूज्यमाना तु ताभिः सा राज्ञा चैव विशेषतः पूज्यमाना तु ताभिः सा राज्ञा चैव विशेषतः उवास तत्र सुखिता कञ्चित् कालं सह द्विजा उवास तत्र सुखिता कञ्चित् कालं सह द्विजा ॐ तत्सत् इत्यार्षे ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये वाल्मीकीये आदिकाव्ये बालकाण्डे एकादशः सर्गः बालकाण्डे एकादशः सर्गः From the verse. पूज्यमानम् ओ
पूज्यमाना तु ताभिः सा राज्ञा चैव विशेषतः उवास तत्र सुखिता कञ्चित् कालं सह द्विजा ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे एकादशः सर्गः। पूज्यमाना तु ताभिः सा राज्ञा चैव विशेषतः उवास तत्र सुखिता कञ्चित् कालं सह द्विजा ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे एकादशः सर्गः। Hari Om. Yes, Grace, we have completed this sarga, but we are going straight away without stopping into the 12th sarga. Shobhaji, please come. द्वादश सर्गः। ततः काले बहुतिथे कस्मिंश्चित् सुमनोहरे वसन्ते समनुप्राप्ते राज्ञो यष्टुं मनोभवत् ततः काले बहुतिथे कस्मिंश्चित् सुमनोहरे वसन्ते समनुप्राप्ते राज्ञो यष्टुं मनोभवत् ततः काले बहुतिथे कस्मिंश्चित् सुमनोहरे वसन्ते समनुप्राप्ते राज्ञो यष्टुं मनोभवत् ततः काले बहुतिथे कस्मिंश्चित् सुमनोहरे वसन्ते समनुप्राप्ते राज्ञो यष्टुं मनोभवत् ततः प्रणम्य शिरसा तं विप्रन्देववर्णिनम् यज्ञाय वरयामास सन्तानार्थं कुलस्य च ततः प्रणम्य शिरसा तं विप्रन्देववर्णिनम् यज्ञाय वरयामास सन्तानार्थं कुलस्य च यज्ञाय वरयामास सन्तानार्थं कुलस्य च ततः प्रणम्य शिरसा तं विप्रन्देव Could you start again? ततः प्रणम्य शिरसा तं विप्रन्देववर्णिनम् यज्ञाय वरयामास सन्तानार्थं कुलस्य च ततः प्रणम्य शिरसा तं विप्रन्देववर्णिनम् यज्ञाय वरयामास सन्तानार्थं कुलस्य च तथेति च स राजानम् उवाच वसुधाधिपम् संभारा
संभारा संभ्रियन्तान्ते संभारा संभ्रियन्तान्ते तुरगश्च विमुच्यताम् तुरगश्च विमुच्यताम् तथेति च स राजानम् उवाच वसुधाधिपम् तथेति च स राजानम् उवाच वसुधाधिपम् संभारा संभ्रियन्तान्ते तुरगश्च विमुच्यताम् संभारा संभ्रियन्तान्ते तुरगश्च विमुच्यताम् तथेति च स राजानम् उवाच वसुधाधिपम् संभारा संभ्रियन्तान्ते तुरगश्च विमुच्यताम् तथेति च स राजानम् उवाच वसुधाधिपम् संभारा संभ्रियन्तान्ते तुरगश्च विमुच्यताम् सरैवाश्चोत्तरे तीरे सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम् यज्ञभूमिर्विधीयताम् ततो ब्रवीन् नृपो वाक्यम् ततो ब्रवीन् नृपो वाक्यम् ब्राह्मणान् वेदपारगान् ब्राह्मणान् वेदपारगान् सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम् सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम् ततो ब्रवीन् नृपो वाक्यम् ब्राह्मणान् वेदपारगान् ततो ब्रवीन् नृपो वाक्यम् ब्राह्मणान् वेदपारगान् सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम् ततो ब्रवीन् नृपो वाक्यम् ब्राह्मणान् वेदपारगान् Veda, did you say Vedya? I did, sorry. I'll just redo that line. Tato braveen ripo vakyam brahmanan veda paragan सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम् ततो ब्रवीन् नृपो वाक्यम् ब्राह्मणान् वेदपारगान् सुमन्त्रावाहय क्षिप्रम् ऋत्विजो ब्रह्मवादिनः मृत्विजो ब्रह्मवादिनः ऋत्विज क्षिप्रम् mo has gone with क्षिप्रम् balance is ऋत्विजो ऋत्विजो ब्रह्मवादिनः यज्ञं वामदेवञ्च सुयज्ञो वामदेवञ्च जाबालिमथ काश्यपम् जाबालिमथ काश्यपम् सुमन्त्रावाहय क्षिप्रम् क्षिप्र is a द्वित्वा यक्षि सुमन्त्रावाहय क्षिप्रम् ऋत्विजो ब्रह्मवादिनः सुमन्त्रावाहय क्षिप्रम् ऋत्विजो ब्रह्मवादिनः यज्ञं वामदेवञ्च जाबालिमथ काश्यपम् सुयज्ञो वामदेवञ्च जाबालिमथ काश्यपम् सुमन्त्रावाहाय क्षिप्रम् ऋत्विजो ब्रह्मवादिनः सुयज्ञो वामदेवञ्च जाबालिमथ काश्यपम् मन्त्रावाहय क्षिप्रम् ऋत्विजो ब्रह्मवादिनः सुयज्ञं वामदेवं च जाबालिमथ काश्यपम्
We have 2-3 minutes left. We will continue. Purohitam vasishtham cha पुरोहितं वसिष्ठं च ye chanye dvijasattamaha ये चान्ये द्विजसत्तमाः ततः सुमन्त्रस्त्वरितम् ततः सुमन्त्रस्त्वरितं गत्वा त्वरितविक्रमः गत्वा त्वरितविक्रमः पुरोहितं वसिष्ठं च ये चान्ये द्विजसत्तमाः पुरोहितं वसिष्ठं च ये चान्ये द्विजसत्तमाः ततः सुमन्त्रस्त्वरितं गत्वा त्वरितविक्रमः ततः सुमन्त्रस्त्वरितं गत्वा विक्रमः पुरोहितं वसिष्ठं च ये चान्ये द्विजसत्तमाः ततः सुमन्त्रस्त्वरितं गत्वा विक्रमः पुरोहितं वसिष्ठं च ये चान्ये द्विजसत्तमाः ततः सुमन्त्रस्त्वरितं गत्वा त्वरितविक्रमः समानयत् तान् सर्वान् समस्तान् वेदपारगान् तान् पूजयित्वा धर्मात्मा राजा दशरथस्तदा धर्मार्थसहितं युक्तं श्लक्ष्णौ वचनमब्रवीत् मम तातप्यमानस्य उत्तरार्थं नास्ति वै सुखम् उत्तरार्थं हयमेधेन यक्ष्यामीति मतिर्मम तदहं यष्टुमिच्छामि हयमेधेन कर्मणा समानयत् तान् सर्वान् समस्तान् वेदपारगान् तान् पूजयित्वा धर्मात्मा राजा दशरथस्तदा धर्मार्थसहितं युक्तं श्लक्ष्णौ वचनमब्रवीत् मम तातप्यमानस्य पुत्रार्थं नास्ति वै सुखम् पुत्रार्थौ हयमेधेन यक्ष्यामीति मतिर्मम तदहं यष्टुमिच्छामि हयमेधेन कर्मणा समानयत् तान् सर्वान् समस्तान् वेदपारगान्
तान् पूजयित्वा धर्मात्मा राजा दशरथस्तदा धर्मार्थसहितं युक्तं श्लक्ष्णौ वचनमब्रवीत् मम तातप्यमानस्य पुत्रार्थं नास्ति वै सुखम् पुत्रार्थं हयमेधेन यक्ष्यामीति मतिर्मम तदहं हयमेधेन कर्मणा. Very sweet chanting. समानयत् सतान् सर्वान् समस्तान् वेदपारगान् तान् पूजयित्वा धर्मात्मा राजा दशरथः सदा धर्मार्थसहितं युक्तं श्लक्ष्णौ वचनमब्रवीत् मम तातप्यमानस्य पुत्रार्थं नास्ति वै सुखम् पुत्रार्थं हयमेधेन यक्ष्यामीति मतिर्मम तदहं यष्टुमिच्छामि हयमेधेन कर्मणा. We have reached 12th sarga. We have completed 9. We'll stop over here for today. We can actually steal some more verses and the time is there till the daily Gita. If you all don't mind, then I can continue for another 5 minutes. One volunteer, only one. Varshaji, I would like to. I don't know why I'm not able to put my hand up. I've been trying. Oh, okay. So- Come, Lataji. So probably that is why your icha is there. So now this extension of Yeah, classes. and I've been trying to do it so many times and it keeps going off. That's the prompt. It came that I just want to. Okay, let us do it. Rishi Yeah, thanks. Putra Prabhavena ऋषिपुत्र प्रभावेण Kaman Prapsyami Chapyaham कामान् प्राप्स्यामि चाप्यहम् Tatas Sadviti Tadvakyam ततः साध्विति तद्वाक्यम् Brahmana Pratyapoojayan ब्राह्मणाः प्रत्यपूजयन् Vasishtha Pramukha Sarve वसिष्ठप्रमुखाः सर्वे Parthivasya Mukhachutam पार्थिवस्य मुखाच्युतम् Rishyashringapurogascha ऋष्यशृङ्गपुरोगाश्च Pratyuchurnrupatim tada प्रत्यूचुर्नृपतिं तदा Rishiputra Prabhavena Kaman Prapsyami Chapyaham ऋषिपुत्रप्रभावेण कामान् प्राप्स्यामि चाप्यहम् Tatas Sadviti Tadvakyam Brahmana Pratyapoojayan ततः स्वाध्विति तद्वाक्यम् Svano Sadvi ततः साध्विति तद्वाक्यम् ब्राह्मणाः प्रत्यपूजयन् Vasishtha Pramukha Sarve Parthivasya Mukhachutam वसिष्ठप्रमुखाः सर्वे वसिष्ठप्रमुखाः सर्वे पार्थिवस्य मुखाच्युतम् Rishyashringapurogascha Pratyuchurnrupatim tada ऋष्यशृङ्गपुरोगाश्च प्रत्यूचुर्नृपतिं तदा ऋषिपुत्रप्रभावेण कामान् प्राप्स्यामि चाप्यहम् ततः साध्विति तद्वाक्यम् ब्राह्मणाः प्रत्यपूजयन् वसिष्ठप्रमुखाः सर्वे पार्थिवस्य मुखाच्युतम् ऋष्यशृङ्गपुरोगाश्च प्रत्यूचुर्नृपतिं तदा
Niswaras nakara. Rishiputra prabhavena कामान् प्राप्स्यामि चाप्यहम् ततः साध्विति तद्वाक्यम् ब्राह्मणाः प्रत्यपूजयन् वसिष्ठप्रमुखाः सर्वे पार्थिवस्य मुखाच्युतम् ऋष्यशृङ्गपुरोगाश्च प्रत्युचर्नृपतिम् तदा संहाराः सम्भ्रियन्तान्ते संभारा संभ्रियन्तान्ते तुरगश्च विमुच्यताम् तुरगश्च विमुच्यताम् सरैवाश्चोत्तरे तीरे सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम् यज्ञभूमिर्विधीयताम् संहारा सम्भ्रियन्तान्ते तुरगश्च विमुच्यताम् संभारा संभ्रियन्तान्ते तुरगश्च विमुच्यताम् सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम्. Third and fourth verse, same lines these are. सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम् संभारा संभ्रियन्तान्ते तुरगश्च विमुच्यताम् सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम् संहारा सम्भ्रियन्तान्ते तुरगश्च विमुच्यताम् सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम् सर्वथा प्राप्स्यसे पुत्रान् सर्वथा प्राप्स्यसे पुत्रान् चतुरोमितविक्रमान् चतुरोमितविक्रमान् यस्य ते धार्मिकी बुद्धिः यस्य ते धार्मिकी बुद्धिः यं पुत्रार्थमागता इयं पुत्रार्थमागता सर्वथा प्राप्स्यसे पुत्रान् चतुरोमितविक्रमान् सर्वथा प्राप्स्यसे पुत्रान् चतुरोमितविक्रमान् यस्य ते धार्मिकी बुद्धिः इयं पुत्रार्थमागता यस्य ते धार्मिकी बुद्धि इयं बुद्धिः यस्य ते धार्मिकी बुद्धिः इयं पुत्रार्थमागता सर्वथा प्राप्स्यसे पुत्रान् चतुरोमितविक्रमान् यस्य ते धार्मिकी बुद्धिः इयं पुत्रार्थमागता सर्वथा प्राप्स्यसे पुत्रान् चतुरोमितविक्रमान् यस्य ते धार्मिकी बुद्धिः इयं पुत्रार्थमागता ततः प्रीतो भवद्राजा ततः प्रीतो भवद्राजा श्रुत्वा तु द्विजभाषितं तु द्विजद्वित्वा श्रुत्वा तु द्विजभाषितम् अमात्यानब्रवीद्राजा इज द्वित्वा अमात्यानब्रवीत् राजा हर्षेणेदं शुभाक्षरम् हर्षेणेदं शुभाक्षरम् ततः प्रीतो भवद्राजा श्रुत्वा तु द्विजभाषितम् ततः प्रीतो भवद्राजा श्रुत्वा तु द्विजभाषितम् मात्यानब्रवीद् राजा हर्षेणेदं शुभाक्षरम् अमात्यानब्रवीत् राजा हर्षेणेदं शुभाक्षरम् ततः प्रीतो भवद्राजा श्रुत्वा तु द्विजभाषितम् अमात्यानब्रवीत् राजा हर्षेणेदं शुभाक्षरम्
ततः प्रीतो भवद्राजा श्रुत्वा तु द्विजभाषितम् अमात्यानब्रवीद्राजा हर्षेणेदं शुभाक्षरम् गुरूणां वचनात् शीघ्रम् गुरूणां वचनात् शीघ्रम् संभाराः सम्भ्रियन्तु मे संभाराः सम्भ्रियन्तु मे समर्थाधिष्ठितश्चाश्वः समर्थाधिष्ठितश्चाश्वः सोपाध्यायो विमुच्यता सोपाध्यायो विमुच्यताम् गुरूणां वचनात् शीघ्रम् गुरूणां वचनात् शीघ्रम् संभारा सम्भ्रियन्तु मे गुरूणां वचनात् शीघ्रं शीघ्रम् शीघ्रम् गुरूणां वचनात् शीघ्रं शीघ्रं गुरूणां वचनात् शीघ्रं संभारा सम्भ्रियन्तु मे समर्थाधिष्ठितश्चाश्वः सोपाध्यायो विमुच्यताम् गुरूणां वचनात् शीघ्रं संभारा सम्भ्रियन्तु मे समर्थाधिष्ठितश्चाश्वः सोपाध्यायो विमुच्यताम्. With His Krupa, we stole some more verses and completed. And I'm so tempted to complete the chapter, but we won't do. There's only 1 minute for daily Gita, and I'll keep feeling like this some more. It doesn't happen because I'm seeing the same feeling in Bhagavad when I chant. I'm supposed to chant 1 chapter, then I stole little time. I did 2 chapters, then I did 3 chapters, and now I'm doing 5 chapters, and I feel I should not stop and I need to continue. It gives that temptation every night while I record. So same feeling is that don't stop and steal some more time and start some more verses and some more verses. But I think we'll stop for here. His grace on us that we are able to hold this scripture in hand. And I hope you're parallelly reading the meaning before the next class comes. And read a little ahead also and keep so that when we chant the verses, it becomes easy. And then we'll soon see once our routine settles, we have to also work on Mahabharata. That text everybody should buy, should bring it in house. That's the intention. So unless the class doesn't happen, the text doesn't come in house. All these myths that, oh, Mahabharata, if you keep in house, this will happen. Mahabharata should be kept in house. It is our itihasa, it is our dharma grantha. What is there in Mahabharata, that's all is in the world. Apart from that, there is nothing else in the world. So we must have. So start collecting Mahabharata copies if you get. Sometime soon, we will organize that session. That's not a teaching session. Those who know to chant will be chanting the verses and we'll be just doing Parayan of Mahabharata. So everybody will take turns. Some 20-25 verses, somebody chants and followed by another 20-25 verses. Like that, we'll just keep reading the verses and meaning somebody will read at home on their own sweet time. But the text we should hold. And it's addiction. When you get into the scriptures, you really feel that, yes, like that. And that feeling, till that feeling comes, we'll have to, I think, keep chanting. It will come soon. Okay, so with His grace, let us stop and enter the daily Gita session. If anybody has any time, any doubt, any difficulty, please do not hesitate to message me on WhatsApp and I will deal with all the answers possible with my capacity to I'll try to answer that over there. Okay. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om
Shri Sita Ramachandrarpanamastu. Jai Shri Ram. Hari Om everyone. Thank you. Do join for daily Thank you. Gita. Thank Hari Om. you. Thank you. Hari Om. Hari Om, Hari Om. Manshaji. Thank you so Hari Om. much. Thank you so much. Oh, Balaman Singh, pranams Balaman. I missed to call your name right before next week. Next week. I joined. I joined little late. So That's what I missed. next Okay. week I'll show my hand. Okay. If I see in the video, I'll show my hand. Okay. Yes. Okay. Hari Om Ji. Hari Om. Thank you very much.